नमो नमः। मम नाम माचर्ल उमामहेश्वररावु इति। अहं शृङ्गेरीस्थ श्री राजीव गांधी परिसरे श्री भारती तीर्थशास्त्र समुत्कर्ष केन्द्रे साहित्य विभागे अतिथि प्राध्यापक रूपेण अधुना कार्यं कुर्वन् अस्मि। अधुना रसवदलङ्कार विषये यथामति विचारम् उपस्थापयामि। अलंकार शास्त्र संप्रदायः रस अलंकार रीति ध्वनि वक्रोक्ति औचित्यमिति षट् संप्रदायाः विद्यन्ते। रसस्य भरतमहामुनिः, अलंकारस्य शास्त्रस्यास्य भामह रुद्रट उद्भटादि आचार्याः, रीतेः वामनाचार्यः, ध्वनेः आनन्दवर्धनाचार्यः, वक्रोक्तेः कुन्तकाचार्यः, औचित्यस्य क्षेमेन्द्राचार्यश्च प्रवर्तकाः सन्ति। काव्यशास्त्रे अलङ्कारशास्त्रस्य महत्त्वं चन्द्रालोके जयदेवेन इत्थं प्रोक्तमस्ति। अंगीकरोति यः काव्यं शब्दार्थावनलङ्कृति असौ न मन्यते कस्माद् अनुष्णमनलङ्कृति। यः अलङ्काररहितौ शब्दार्थौ काव्यम् इति अंगीकरोति सः अग्नेः शीतलत्वं कथं वा नाङ्गीकरोति इति। अर्थात् अग्नेः दाहकस्वभावः यथा सहजः तथैव काव्यस्य अलङ्कारस्य सौन्दर्यमपि शब्दार्थौ एव सहकरोति इति तत्र उद्देश्यं वर्तते। तत्र अलङ्कारेषु रसवदलङ्कारस्य विचारम् अधुना करोमि। रसः अस्य अस्ति इति रसवान्, रसवांश्च असौ अलङ्कारश्च रसवदलङ्कारः। अत्र प्राशस्त्ये मतु प्रत्ययः। यथा भूमनिन्दा प्रशंसा नित्ययोगेति शायिने सम्बन्धेस्ति विवक्षायां भवन्ति मधुवादयः। एवमेव रसेन तुल्यः रसवत् तथा रसयोगात् रसवत् इति व्युत्पत्तिश्च दृश्यते। रसवदलङ्कारस्य विषये विशिष्टं स्वीयं विचारम् आनन्दवर्धनाचार्यः द्वितीयोद्यौते पञ्चमकारिकायां प्रकटितवान्। प्रधानेऽन्यत्र वाक्यार्थे यत्राङ्गन्तु रसादयः काव्ये तस्मिन् अलङ्कारो रसादिरिति मे मतिः इति। यस्मिन् काव्ये प्रधानतया अन्योर्थः वाक्यार्थीभूतः तस्य च अङ्गभूता ये रसादयः ते रसादेरलङ्कारस्य विषया इति आनन्दवर्धनाचार्याणां मतम्। यत्रैको रसः रसान्तरस्य अङ्गत्वमवाप्नोति तत्र रसवदलङ्कारः। अर्थात् काव्ये अलङ्कारतया स्थितः रसः रसवदलङ्कार इति स्वीक्रियते। स च रसवदलङ्कारः द्विविधः, शुद्धः संकीर्णश्च। तत्र शुद्धो यथा किं हास्येन न मे प्रियास्यसि पुनः प्राप्तश्चिराद्दर्शनं केयं निष्करुण प्रवासरुचिता केनासि दूरीकृतः स्वप्नान्तेष्विति ते वदन् प्रीतमव्यासक्तकण्ठग्रहो बुद्ध्वा रोदिति रिक्तबाहुवलयस्तारं रिपुस्त्रीजनः। भोः मया सह किमर्थं हास्यचेष्टादिकं ते? बहोः कालादनन्तरं मत्समीपमागतोऽसि।
कृपया पुनर्मागच्छ वेदया विहीना कुतो वा ईदृशी रुचिः प्रवासे मत्तः क एवं दूरीकरोति स्वप्नान्तेषु इत्थं स्वप्रियकण्ठं परिष्वजमानाः ते शत्रुजनाः निद्रायाः प्रतिबुद्ध्य रिक्तबाहुयुक्ताः सन्तः उच्चैः विलपन्ति इति श्लोकस्य भावः। श्लोकस्मिन् शोकस्थायिभावेन स्वप्नदर्शनोद्दीपितेन करुणरसेन चर्व्यमानेन सुन्दरीभूतो नरपतिप्रभावो भातीति करुणरसः शुद्धो रसवदलङ्कारः संकीर्णो यथा क्षिप्तो हस्तावलग्नः प्रसभमविहतोऽप्याददानोऽंशुकान्तम् गृह्णन् केचेष्वपास्तश्चरणनिपतितो नेक्षितः सम्भ्रमेण आलिङ्गन्योऽवधूतस्त्रिपुरयोतिभिः साश्रुनेत्रोत्पलाभिः कामी वाद्रापराधः सदहतु दुरितं शाम्भवो वश्चराग्निः। अयं श्लोकः अमरुकमहाकविना विरचित अमरुकशतके मङ्गलश्लोकरूपेण विलसति। अस्य भावार्थः यश्च शराग्निः अश्रुभिः युक्त कुवलय नयनैः त्रिपुरासुरयुवतिभिः कृतनवापराधकामुकैव स्पृष्टहस्ताभ्यां दूरं क्षिप्यमानः बलाद्वस्त्रं गृह्णन् प्रक्षिप्तः केशेषु पतन् सपदि पादयोः निपतन् तत्क्षणे परिष्वज्यमानः तिरस्क्रियमानः सः त्रिनयनस्य बाणाग्निः युष्माकं पापं भस्मीकरोत्विति। अत्र परमशिवस्य शराग्निः अस्माकं पापं भस्मीकरोत्विति प्रार्थयन् कविः करुणरसस्य अङ्गत्वेन कामीव इति व्यपदेशात् विप्रलम्भशृङ्गारो अङ्गतां गतीति संकीर्णरसवदलङ्कारः भवति। तत्र रसवदलङ्कारविषये आनन्दवर्धनाचार्यः एवं कथयति, किन्तु रसवदलङ्कारे प्राचीन आचार्याणां मतं किञ्चित् भिन्नमेव अस्ति। तर्हि आनन्दवर्धनाचार्यः एवं प्रतिपादयति, यत्र रसादिः अलङ्कारिः तत्र असौ ध्वनिः, तस्य च उपमादयो अलङ्कारः। यत्र च रसादिः अन्यं वाक्यार्थम् अलङ्करोति तत्र असौ रसादिरलङ्कारः इति कथ्यते। तर्हि प्राचीनानां मतं किमित्युक्तौ, यत्र काव्ये चेतनवस्तुवृत्तान्तः वर्णितः अस्ति तत्र रसवदलङ्कारः इति उद्भटादीनां प्राचीन आचार्याणां सिद्धान्तः। यदि चेतनानां वाक्यार्थी भावो रसादेः अलङ्कारस्य विषये इत्युच्यते, उपमादीनाम् अलङ्काराणां प्रविरलविषयता निर्विषयता वा स्यात्। यतोहि काव्ये प्रयुक्तः सर्वोऽपि अचेतनवस्तुवृत्तान्तः अन्ततो गत्वा चेतनवस्तुवृत्तान्तयोजनया रसवदलङ्कारस्य विषयः भवति। तस्मात् काव्ये रसवदलङ्कार एव सर्वदा भविष्यति, न तु उपमादयो अलङ्काराः। यदि चेतनानां वाक्यार्थी भावः रसादेः अलङ्कारस्य विषयः तर्हि उपमादयो अलङ्काराः निर्विषयाः स्युः। यथा तरङ्गप्रूभङ्गा इत्यस्मिन् श्लोके अचेतनायाः सरितः चरिते मानिन्याः वृत्तान्तारोपात् सरसता सहृदयैः अनुभूयते। रसवदलङ्कारविषये पूर्वोक्त नियमानुसारेण अत्र रसध्वनित्वं नैव भवति इति दोषः। एवञ्च तेषां गोपवधू विलास सुहृदाम् इत्यस्मिन् श्लोकेऽपि
जडलतावेश्मवृत्तान्ते चेतन नर्म सचिव वृत्तान्तारोपात् रसवत्ता अस्त्येव। अनेन चेतनानां वाक्यार्थी भावे रसवदलङ्कार इति प्राचां सिद्धान्तः चिन्त्य। धन्यवादाः।